रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राजलाभं इं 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 सिद्धियोगं नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राजलाभं इं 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 सिद्धियोगं नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं
सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तं
विषज्वरहरणं वेद वेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम् मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यम् जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णम् दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेद वेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम् मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यम् जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णम् दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेद वेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम्
मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यम् जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णम् दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम् मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यम् जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं ब्रह्मगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णम् दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम् मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यम्
जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं रम्भगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णम् दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम् मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यम् जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं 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 साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं रम्भगम्भीरभीमं हं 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 अट्टहासम् सूरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसम् सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णम् दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं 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 ब्रह्मतेजम् गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षम् मणिमयमकुटं मायमाया स्वरूपं खं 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 कालचक्रम् सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यम् जलनिधिकलनं सौम्य साम्राजलाभम् इं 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 सिद्धियोगम् नतजनसदयम् आर्यपूजार्तिताङ्गम् इं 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 सिंहनादम्
अमृतकरतलम् आदि अन्त्य प्रकाशम् इं चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि सं साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सत्तगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं सं सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं सावधानम् सकलदिशयशं रामदूतं नमामि हं हंसरूपम् स्फुटविकटमुखं सूक्ष्मावतारं हं अन्तरात्मम् रविशशिनयनं रम्भगम्भीरभीमं हं अट्टहासम् सुरवरनिलयम् ऊर्ध्वरोमं करालं हं हंसम् सकलदिशयशं रामदूतं नमामि।